अथ द्विचत्वारिंशोऽध्यायः। सिंहराशेः मघानक्षत्रस्य तृतीयचरणम्। शिव उवाच अयोध्यायां विशालाक्षी कुलालो वसति प्रिये मन्थरा ग्राममध्ये वै स्वकर्म निरतः सदा पात्रं वै मृण्मयं देवी प्रकरोति सदा प्रिये तस्य मित्रं समायातो ब्राह्मणो वेदपारगः तस्य स्त्री च महादुष्टा ब्राह्मणी व्यभिचारिणी कुलालतो भवत् प्रीतिः मैथुने प्रकरोति सा ब्राह्मण्यां गमनं नित्यं बहुवर्षं निरन्तरम् एवं बहुगते काले समतीते सुरेश्वरी कुलालस्य ततो मृत्युः प्रौढे जाते सुरेश्वरी पश्चात् तस्य मृता पत्नी या पुरा व्यभिचारिणी यमदूतैर्महाघोरे कर्दमे नरके प्रिये यमाज्ञया च निक्षिप्तौ वर्षलक्षत्रयशुभे अनुगामिनी समायाता वर्षलक्षत्रये सती नरकार्णवमुद्धृत्य स्वपत्नी च ततः प्रिये मृत्युलोके ततो जाता धनधान्ययुतौ तदा पुत्रकन्याविहीनश्च मृतवत्सा त्वमाप्तवान् ब्राह्मणी गमना देवी बहुरोगश्च जायते अतः शान्ति प्रवक्ष्यामि शृणुत्वं गिरिजे शुभे सर्वस्वदानं कर्तव्यं रुद्रमन्त्रं जपं तथा पूजा कार्या पार्थिवानां वाटिकारोपणं तथा हरिवंशं श्रवणं चैव भूमिदानं तथैव च गायत्री मूलमन्त्रेण लक्षजाप्यं तथा प्रिये होमं च कारये देवी तिलधान्यादितण्डुलैः कुण्डे वै कारयामास चतुष्कोणे सुरेश्वरी दशांशहवनं देवी विधिवत् कारयेद्बुधः दशवर्णां ततो दद्यात् स्वर्णनिष्कचतुष्टयं ब्राह्मणान् भोजयेत् षष्टिं पायसानैः शर्करैः भूम्या दानं ततो दद्यात् तिलान् दद्यात् प्रयत्नतः एवं कृतं न सन्देहो वंशो भवति नान्यथा सर्वे रोगा क्षयं यान्ति न च कन्या प्रसूयते काकवन्ध्या लभेत् पुत्रं मृतवत्सा च पुत्रिणी इति 24 अध्यायः।